श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं नवसप्ततितमः सर्गः। निर्गतं मकराक्षं ते दृष्ट्वा वानरपुङ्गवाः आप्लुत्य सहसा सर्वे योद्धुकामा व्यवस्थिताः। ततः प्रवृत्तं सुमह तद् युद्धं लोमहर्षणं निशाचरैः प्लवङ्गानां देवानां दानवैरिव वृक्षशूलनिपातैश्च गतापरिगपातनैः अन्योन्यं मर्दयन्ति स्म तदा कपिनिशाचराः। शक्तिखड्गदाकुन्तैः तोमरैश्च निशाचराः पट्टिषैर्बिन्दपालैश्च बाणपातैः समन्ततः पादमुद्गरदण्डैश्च निर्गातैश्चापरैस्तथा कदनं कपिसिंहानां चक्रुस्ते रजनीचराः। बाणौ गैरर्दिताश्चापि करपुत्रेण वानराः सम्भ्रान्तमनसः सर्वे दुर्भयपीडिताः। तादृष्ट्वा राक्षसा सर्वे द्रवमाणान् वनौकसः नेदुस्ते सिंहवदृप्ता राक्षसाजितकाशिनः। विद्रवत्सु तदा तेषु वानरेषु समन्ततः रामस्थान् वारयामास शरवर्षेण राक्षसान्। वारितान् राक्षसान् दृष्ट्वा मकराक्षो निशाचरः कोपानलसमाविष्टो वचनं छेदमब्रवीत्। तिष्ठ राममया सार्धं द्वन्द्वयुद्धं भविष्यति त्याजयिष्यामि ते प्राणान् धनुर्मुक्तैशितैशरैः। यत्तदा दण्डकारण्ये पितरं हतवान् मम तदग्रत स्वकर्मस्थं स्मृत्वा रोषोऽपि वर्धते दह्यन्ते वृषसमङ्गानि दुरात्मान् मम राघव। यन्मयासि न हृष्टस्त्वं तस्मिन् काले महावने दिष्ट्यासि दर्शनं राम मम त्वं प्राप्तवानिह। काङ्क्षितोऽसि क्षुतार्थस्य सिंहस्येवेतरो मृगः अद्य मध्वानमेघेन प्रेतराङ्विषयं गतः ते त्वया निहता शूरा सहतैश्च वसिष्यसि। बहुनात्र किमुक्तेन शृणु राम वचो मम पश्यन्तु सकला लोकास्त्वां मां चैव रणाजिरे। अस्त्रैर्वा गदया वापि बाहुभ्यां वारणाजिरे अभ्यस्तं येन वा राम वर्ततां तेन वा मृगम्। मकराक्षवच श्रुत्वा रामो दशरथात्मजः अब्रवीत् प्रहसन् वाक्यम् उत्तरोत्तरवादिनं कत्तसे किं वृता रक्षो बहून्यस्सदृशानि ते नरणे शक्यते जेतुं विना युद्धेन वाग्बलात्। चतुर्दशसहस्राणि रक्षसां त्वत्पिता च यः त्रिशिरा दूषणाश्चापि दण्डके निहतो मया स्वाशिताश्चापि मांसेन गृध्रगोमायुवायस भविष्यन्त्यद्य मयि पाप तीक्ष्णतु तुण्ड नकाङ्कुशाः। राघवेणैव मुक्तस्तु मकराक्षो महाबलः बाणौ गानमुचस्तस्मै राघवाय रणाजिरे। ताच्छराञ्छरवर्षेण रामाश्चिच्छेदनौ नैकदां निपेतुर्भुवि विच्छिन्ना रुक्मपुङ्कासवाससः सुवाससः तद्युद्धमभवत् तत्र समेत्यान् योन्यमोजसा करराक्षसपुत्रस्य सूनो दशरथस्य च। जीमूतयोरिवाकाशे शब्दो ज्यातलयोरिव
धनुर्मुक्तस्वनोऽन्योन्यम् श्रूयते चरणाजिरे देवदानवगन्धर्वाः किन्नराश्यमहोरगाः अन्तरिक्षगता सर्वे द्रष्टुकामास्तदद्भुतम् विद्धमन्योन्ययगात्रेषु द्विगुणं वर्धते बलम् कृतप्रतिकृतान्योन्यं कुरुतां तौ रणाजिरे राममुक्तान् सुबानौगान् राक्षसस्त्वच्छिनद्रणे रक्षो मुक्तांस्तु रामो वै नैकदा प्राच्छिन्नचरैः बाणौघविदता सर्वा दिशश्च प्रदिशस्तथा सञ्चन्ना वसुधा चैव समन्तान्न प्रकाशते ततः क्रुद्धो महाबाहुर्धनुश्चिच्छेद संयुगे अष्टाभिरत नाग नाराचैः सूतं विव्याध राघव वित्त्वा रथं शरैरामो हत्वा अश्वान पातयत् विरतो वसुधास्तस्स महाराक्षो निशाचरः तत्तिष्ठत् वसुधां रक्ष शूलं जग्राह पाणिना त्रासनं सर्वभूतानां युगान्ताग्निसमप्रभं दुरवापं महच्छूलं रुद्रदत्तं भयङ्करम् जाज्वल्यमानमाकाशे संहारास्त्रमिवापरं यं दृष्ट्वा देवता सर्वा भयार्ता विद्रुता दिशः विभ्राम्य च महच्छूलं प्रज्वलन्तं निशाचरः सक्रोधात् प्राहिणो तस्मै राघवाय महात्मने तमापतन्तं ज्वलितं करपुत्रकराच्युतम् बाणैः चतुर्भिराकाशे शूलं चिच्छेद राघवः सभिन्ना नैकदा शूलो दिव्यहाटकमण्डितः व्यतीर्यत महोल्केव रामबाणादितो भुवि तच्छूलं निहतं दृष्ट्वा रामेणाक्लिष्टकर्मणा साधु साध्विति भूतानि व्याहरन्ति न भोगताः तं दृष्ट्वा निहतं शूलं महाराक्षो निशाचरः मुष्टियुद्यम्य काकुत्स्थं तिष्ठतिष्ठेति चाब्रवीत् सतं दृष्ट्वा पतन्तं तु प्रहस्य रघुनन्दनः पावकास्त्रं ततो रामः सन्ददे तु शरासने तेनास्त्रेण हतं रक्षः काकुस्तेन तदारणे सच्छिन्न हृदयं तत्र पपात च ममार च दृष्ट्वा ते राक्षसा सर्वे मकराक्षस्य पातनं लङ्कामेव प्रधावन्त रामबाणमयादिताः दशरथ नृपसूनुबाणवेगै रजनिचरं निहतं करात्मजं तं प्रददृशुरत देवतां प्रगृष्टा गिरिमिव वज्रहतं यथा विकीर्णम् इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे नवसप्ततितमः सर्गः।